ଡେକୋରେସନ୍ ସରିକରି ଆମର୍ ପୂଜା ହେବା। ଦେଖୁନ୍ ତାହେଲେ, ଆପଣଙ୍କୁ ଦେଖୁଛେ ପୂଜା। ଏଥର ଟିକେ ପିଲା କମ୍ ଥିଲେ, ବାକି ଏଥର ଟିକେ ଦିନେକେ ଏଇଟା କରାହେଇଛି। ଏଇଟା ଆଜି ଦିନେକେ, ଆଜିକା ଦିନେକେ କରାହେଇଛି। ସବୁ ପୁରା ସବୁ ପିଲା ମିଶିକରି କରିଛୁ। ପୁରା ଜଲ୍ଦି ଜଲ୍ଦି ପୁରା କରାହେଇଛି। ତ ଦେଖୁନ୍ ଭାଇ, ଏକ କ୍ୟାମେରା କରିକି ତମକେ ଦେଖୁଛେ। ଭଲ ଲାଗ୍ବା ତମକେ, ଆପଣମାନକେ ପୁଣି ଦେଖୁଛେ। ଆମର ଡେକୋରେସନ୍ ଦେખાମି ଆପଣମାନକେ। ଆଗରୁ ଟିକେ ଦେଖବାର କଥା ଯେ, ବାକି ଦେଖେନି ପାରନି। ଡେକୋରେସନ୍ ହେଇছে। ପୂଜା ପୂଜି ତମକେ ଦେખાମି। ଆପଣମାନେ ଦେଖୁଛେ, ଏଇଟା ଆମର ଗଣେଶ ପୂଜା କମିଟିର ପିଲାମାନେ। ଏଇଟା ଦେଖ, ତ ଏବେ ଦେଖୁନ୍, ଏଇଟା ପୂଜା ଆରମ୍ଭ ହେଇଯାଇଛି, ଗଣେଶ ପୂଜା। क्षिप्रा भोगवती महासुरनदी चित्रोत्पला गण्डुकी पुण्य पुण्यदला समुद्रसहितः कुर्वन्तु ते मङ्गलम्। ॐ अपवित्रो पवित्रवाः सर्ववस्तुनः। ॐ अयमारम्भाय स्वायः शुभं भवतु। द्वादशाक्षरभूतमन्त्रस्य ब्रह्मा ऋषि गायत्री छन्दः प्राणस्य मुखादग्निं प्रजायते। धूपं दीपं समर्पयामि। धूपदीपान्ते अमृतस्वरूपाय नैवेद्यं समर्पयामि। ॐ वीक्षणं प्रक्षणं स्थैलं ताडनं चापकुण्ठनं धेनुमुद्रा महामुद्राः द्रव्यसिद्धिः प्रकटिता। ॐ नमो भगवते कलशादिकुञ्चितवतभ्यममृतस्वरूपाय नैवेद्यं समर्पयामि। प्राणाय स्वाहा, उपानाय स्वाहा, उदनाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा। मुख्य मुख्य अमृतस्वरूपाय नैवेद्यं समर्पयामि। नैवेद्यान्ते प्रभेदनवपि विघ्नं बुधेर्बाणवो विघ्नाभो नघन प्रचण्ड पवनो विघ्नेश्वर पातु माम्। आगच्छ देवदेवेश स्थाने चात्र स्थिरोद्भवः। यावत् पूजा करिष्यामि तावत् सुस्थिरोद्भवः। ॐ श्रीमान् महागणाधिपतये आवाहयामि। महागणाधिपतये स्वागतार्थे पुष्पं समर्पयामि। महागणाधिपतये। ॐ रम्य सुशोभनं दिव्यं सर्वालङ्कारसंयुक्तम्। ॐ महागणाधिपतये आसनं समर्पयामि। महागणाधिपतये पाद्यं समरं। सर्व औषधिके सौम्य लोकलज्जा निवारणे श्रीमान् महागणाधिपतये वस्त्रं समर्पयामि। তলকে কর ভাই, তলকে কর। वस्त्रान्ते उपवस्त्रं समर्पयामि। कटिप्रदशवसनम् उत्तरीय हृदं पुनः तस्य ते परमेशानि कल्पयामि सतेन च। ॐ यज्ञोपवीतं परमं पवित्रं बृहस्पते यत्सहजम् आयुषमग्नं प्रतिमञ्च शुभ्रं यज्ञोपवीतो बलमस्तु तेजः। महागणाधिपतये यज्ञपवितं समर्पयामि। यज्ञपवितान्ते आचमनीयं समर्पयामि। ॐ नानावर्णं सुपुष्पाणि पद्मकैरवरक्तके मन्दारपारिजातानि पुष्पाणि विनियोगयेत्। महागणाधिपतये पुष्पमाल्यं समर्पयामि। श्रीखण्डचन्दनं अधिपतये धूपं समर्पयामि। ॐ वनस्पतिरसो दिव्यं गन्धस्यासु मनोहरम् आघ्रायं सर्वदेवानां धूपयं प्रतीक। ଆପଣମାନଙ୍କୁ ଦେଖାମି ହୋମ ହେବା ଇହାଦେ। ତ ଭିଉଅର୍ସ, ଦେଖୁନ୍, ହୋମ ଆରମ୍ଭ ହେଇଯାଇଛି। ॐ भू स्वाहा भू इदम् अग्नये। ॐ भुव स्वाहा इदं भुव इदम् अग्नये। स्वस्वाहा इदं स्व इदं सूर्यायः। भूर्भुवस्व स्वाहा इदं भूर्भुवस्व इदम् अग्निवायो सूर्यायः। ॐ तन्नो वह्निमरुणस्य वेद्यान् देवस्य हेलो अवयासि शिष्टाचरिष्टोरणे तमसानपभाग्य स्वाहा इदम् अग्नये। अयस्मग्ने स्वाहा इदमग्नेः। ॐ एतशतवरुणे सहस्रवरुण्यासभावितातमहन्तं तेजिन्यग्निविष्णुविश्वनन्दं स्वाहा इदमग्नेः वरुणभ्यः। ॐ गणनान्त्वां गणपतेगुं हवामहे, श्रियनान्त्वां श्रियपतेगुं हवामहे, विधिनान्त्वां विधिपति हवामहे, वसुर्मम स्वाहा। ଫଟୋ ନିଆ ବାଦ ବେଲେ। ॐ गणनान्त्वां गणपतेगुं हवामहे, प्रियनान्त्वां प्रियपतेगुं हवामहे हवामहे, प्रियनान्त्वां प्रियपति हवामहे, निधिनान्त्वां निधिपतेगुं हवामहे, वसुर्ममः स्वाहा इदं गणपतये। ॐ गं गणपतये स्वाहा इदं गणेशाय। ॐ गं गणपतये स्वाहा इदं गणेशाय। ॐ हिरण्यवर्णां धरणीं सुवर्णं रजतस्य ଏ ଛଣ ଏ। ଏଇ ଆଡ଼େ ଦେଖ ରେ, ଏଇ ଆଡ଼େ ଦେଖ। ଚୁମ୍ ପଡ଼। स्वाहा इदं महालक्ष्मी दिव्यै। ॐ महालक्ष्मी दिव्यै स्वाहा इदं महालक्ष्मी दिव्यै। आसासुरासि भवदन्तवल्ली दासेव दासी अथर्ववेदभ्यं स्वाहा इदम् अथर्ववेदभ्यं रव्यादिसप्तवासरिभ्यं स्वाहा, मेषादि द्वादशराशिभ्यं स्वाहा, आवाहित कौसादि पञ्चदेवताभ्यं स्वाहा, स्थानेश्वरि नमस्तुभ्यं सर्वसौख्यप्रदायिनी स्थानकामो प्रदे देवी सदा मङ्गलकारिणी स्वाहा इदं ग्रामदेवताभ्यं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमस्ते स्वाहा इदं इष्टदेवता कुलदेवताभ्यं यजमानस्य इष्टदेवता कुलदेवताभ्यं स्वाहा, स्वाहा स्थानदेवताभ्यं स्वाहा, ॐ वास्तुपुरुषाय स्वाहा सर्वे। ତ ଗାଇସ୍, ଇହାଦେ ହେବା ଆଳତି ହେବା ଇହାଦେ। ପିଲା ଖୋଲ ତାଲ ଧରି ବଜଉଛନ୍ତି। ଜୟ ଗଣେଶ, ଜୟ ଗଣେଶ, ଜୟ ଗଣେଶ ଦେବା। पार्वती पिता महादेवा। ମାତା ପାର୍ବତୀ ପିତା ମହାଦେବା। जय गणेश, जय गणेश, जय गणेश देवा। ଜୟ ଗଣେଶ, ଜୟ ଗଣେଶ, ଜୟ ଗଣେଶ ଦେବା। माता जति पार्वती पिता महादेवा। ମାତା ଜତି ପାର୍ବତୀ ପିତା ମହାଦେବା। एकदन्त दयावन्त चार भुजाधारी। एकदन्त दयावन्त चार भुजाधारी। एकदन्त दयावन्त चार भुजाधारी। एकदन्त दयावन्त चार भुजाधारी। माथे पर तिलक शोभे मूषिके सवारी। माथे पर मूषक शोभे मूषिके सवारी। जय गणेश, जय गणेश, जय गणेश देवा। जय गणेश, जय गणेश, जय गणेश देवा। माता जति पार्वती पिता महादेवा। पार्वती पार्वती पिता महादेवा। ହେଲେ ବର୍ତ୍ତମାନ ଆରତି ସରିଯାଇଛି, ହୋମ ବି ସରିଯାଇଛି। ଦେଖ, ପୁରା ବାନ୍ଧି ହେବାର ଲାଗେ। ଦେଖୁন, ଏଟା।